सदा स्मरामि सुन्दरम्। ऊर्ध्वे हयग्रीवमिष्टं ज्ञानं प्रदं परायणम्। विद्या विज्ञानदातारं नमामि भक्तवत्सलम्। एते पञ्चमुखा शक्त्या हनुमन्तं परं प्रभुम्। एकदेशस्थितं नित्यं सर्वलोकैकपावनम्। सर्वग्रह प्रशमनं सर्वदुष्टविनाशनम्। ओ भूतप्रेतादिसंहारं नमामि भगवान्मुखम्। यः स्मरेत् पञ्चवक्त्रं तं जपेद्वा ध्यायते यदि तस्य नाशयते दैन्यं हनुमान् सर्वकामदः। रामदूतं महावीर्यं पवनात्मजमीश्वरम्। भक्ताभयप्रदं देवं प्रणमामि महाबलम्। सिंहनाद प्रभेणोत्तं राक्षसारि विमर्दनम्। अशेष दुर्गतिं हन्तुं क्षणेन कपिरूपिणम्। मन्त्रयन्त्र निबन्धान्।